ओम श्री गणेशाय नमः। अथ श्री सूर्याष्टकम्। यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः। गावो मृगाः सम्मुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे। आशः समस्ता मुदिता भवन्ति गाढं तमोद्योर्विजहाति विश्वक। ग्राम्या जनः कर्मणि सम्प्रवृत्ताः मार्तण्डमाकाशमणिं तमीडे। स्वाहा स्वधाकाररवं द्विजेन्द्रः कुर्वन्ति कुत्रापि च वेदपाठम्। पान्थां मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे। देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति। गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे। छात्रः सतीर्थेरथवा वयस्वे सार्धं हसन्तो निकटं गुरूणां। गच्छन्ति विद्याध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे। शीतार्तदेहा मनुजः प्रसन्नः कुर्वन्ति कार्याणि समीहितानि। विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे। येन हि कामुस्मिककार्यजातं देवादिसन्तोषकरं विभाति। योऽसौ विवस्वान् सकलार्थदाता मार्ताण्डमाकाशमणिं तमीडे। ब्रह्मेश हर्यादिसमस्तदवाः श्रुता हि नो चाक्षुषगोचरास्ते। साक्षादसौ दृष्टिपुरागतो यो मार्ताण्डमाकाशमणिं तमीडे। सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः। यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः। गावो मृगाः सम्मुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे। आशः समस्ता मुदिता भवन्ति गाढं तमोद्योर्विजहाति विश्वक। ग्राम्या जनः कर्मणि सम्प्रवृत्ताः मार्तण्डमाकाशमणिं तमीडे। स्वाहा स्वधाकाररवं द्विजेन्द्रः कुर्वन्ति कुत्रापि च वेदपाठम्। पान्थां मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे। देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति। गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे। छात्रः सतीर्थेरथवा वयस्वे सार्धं हसन्तो निकटं गुरूणां। गच्छन्ति विद्याध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे। शीतार्तदेहा मनुजः प्रसन्नः कुर्वन्ति कार्याणि समीहितानि। विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे। येन हि कामुस्मिककार्यजातं
देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदाता मार्ताण्डमाकाशमणिं तमीडे ब्रह्मेश हर्यादिसमस्तदवाः श्रुता हि नो चाक्षुषगोचरास्ते साक्षादसौ दृष्टिपुरागतो यो मार्ताण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः गावो मृगाः सम्मुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे आशाः समस्ता मुदिता भवन्ति गाढं तमोद्योर्विजहाति विश्वक ग्राम्या जनः कर्मणि सम्प्रवृत्ताः मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधाकाररवं द्विजेन्द्रः कुर्वन्ति कुत्रापि च वेदपाठं पान्थां मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे छात्रः सतीर्थेरथवा वयस्वे सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्याध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे शीतार्तदेहा मनुजः प्रसन्नः कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे येन हि कामुस्मिककार्यजातं देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदाता मार्ताण्डमाकाशमणिं तमीडे ब्रह्मेश हर्यादिसमस्तदवाः श्रुता हि नो चाक्षुषगोचरास्ते साक्षादसौ दृष्टिपुरागतो यो मार्ताण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः गावो मृगाः सम्मुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे आशाः समस्ता मुदिता भवन्ति गाढं तमोद्योर्विजहाति विश्वक ग्राम्या जनः कर्मणि सम्प्रवृत्ताः मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधाकाररवं द्विजेन्द्रः कुर्वन्ति कुत्रापि च वेदपाठं पान्थां मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे छात्रः सतीर्थेरथवा वयस्वे
सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्याध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे शीतार्तदेहा मनुजः प्रसन्नः कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे येन हि कामुस्मिककार्यजातं देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदाता मार्ताण्डमाकाशमणिं तमीडे ब्रह्मेश हर्यादिसमस्तदवाः श्रुता हि नो चाक्षुषगोचरास्ते साक्षादसौ दृष्टिपुरागतो यो मार्ताण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः गावो मृगाः सम्मुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे आशः समस्ता मुदिता भवन्ति गाढं तमोद्योर्विजहाति विश्वक ग्राम्या जनः कर्मणि सम्प्रवृत्ताः मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधाकाररवं द्विजेन्द्रः कुर्वन्ति कुत्रापि च वेदपाठं पान्थां मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे छात्रः सतीर्थेरथवा वयस्वे सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्याध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे शीतार्तदेहा मनुजः प्रसन्नः कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे येन हि कामुस्मिककार्यजातं देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदाता मार्ताण्डमाकाशमणिं तमीडे ब्रह्मेश हर्यादिसमस्तदवाः श्रुता हि नो चाक्षुषगोचरास्ते साक्षादसौ दृष्टिपुरागतो यो मार्ताण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः गावो मृगाः सम्मुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे आशः समस्ता मुदिता भवन्ति गाढं तमोद्योर्विजहाति विश्वक ग्राम्या जनः कर्मणि सम्प्रवृत्ताः मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधाकाररवं द्विजेन्द्रः कुर्वन्ति कुत्र
कुत्रापि च वेदपाठं पान्थां मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे छात्रः सतीर्थेरथवा वयस्वे सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्याध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे शीतार्तदेहा मनुजः प्रसन्नः कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे येनेहि कामुस्मिककार्यजातं देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदाता मार्ताण्डमाकाशमणिं तमीडे ब्रह्मेश हर्यादिसमस्तदवाः श्रुता हि नो चाक्षुषगोचरास्ति साक्षादसौ दृष्टिपुरागतो यो मार्ताण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः गावो मृगाः सम्मुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे आशः समस्ता मुदिता भवन्ति गाढं तमोद्योर्विजहाति विश्वक ग्राम्या जनः कर्मणि सम्प्रवृत्ताः मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधाकाररवं द्विजेन्द्रः कुर्वन्ति कुत्रापि च वेदपाठं पान्थां मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे छात्रः सतीर्थेरथवा वयस्वे सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्याध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे शीतार्तदेहा मनुजः प्रसन्नः कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे येनेहि कामुस्मिककार्यजातं देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदाता मार्ताण्डमाकाशमणिं तमीडे ब्रह्मेश हर्यादिसमस्तदवाः श्रुता हि नो चाक्षुषगोचरास्ति साक्षादसौ दृष्टिपुरागतो यो मार्ताण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः
गावो मृगाः सम्मुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे आशः समस्ता मुदिता भवन्ति गाढं तमोद्योर्विजहाति विश्वक ग्राम्या जनः कर्मणि सम्प्रवृत्ताः मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधाकाररवं द्विजेन्द्रः कुर्वन्ति कुत्रापि च वेदपाठं पान्थां मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे छात्रः सतीर्थेरथवा वयस्वे सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्याध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे शीतार्तदेहा मनोजः प्रसन्नः कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे येन हि कामुस्मिककार्यजातं देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदाता मार्ताण्डमाकाशमणिं तमीडे ब्रह्मेश हर्यादिसमस्तदवाः श्रुता हि नो चाक्षुषगोचरास्ते साक्षादसौ दृष्टिपुरागतो यो मार्ताण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः गावो मृगाः सम्मुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे आशः समस्ता मुदिता भवन्ति गाढं तमोद्योर्विजहाति विश्वक ग्राम्या जनः कर्मणि सम्प्रवृत्ताः मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधाकाररवं द्विजेन्द्रः कुर्वन्ति कुत्रापि च वेदपाठं पान्थां मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे छात्रः सतीर्थेरथवा वयस्वे सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्याध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे शीतार्तदेहा मनोजः प्रसन्नः कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे येन हि कामुस्मिककार्यजातं देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदाता मार्ताण्डमाकाशमणिं तमीडे ब्रह्मेश हर्यादिसमस्तदवाः
श्रुता हि नो चाक्षुषगोचरास्ते साक्षादसौ दृष्टिपुरा गतो यो मार्ताण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः गावो मृगाः सम्मुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे आशाः समस्ता मुदिता भवन्ति गाढं तमोद्योर्विजहाति विश्वक ग्राम्या जनः कर्मणि सम्प्रवृत्ताः मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधाकाररवं द्विजेन्द्रः कुर्वन्ति कुत्रापि च वेदपाठं पान्थां मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे छात्रः सतीर्थेरथवा वयस्वे सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्याध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे शीतार्तदेहा मनुजः प्रसन्नः कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे येन हि कामुस्मिककार्यजातं देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदाता मार्ताण्डमाकाशमणिं तमीडे ब्रह्मेश हर्यादिसमस्तदवाः श्रुता हि नो चाक्षुषगोचरास्ते साक्षादसौ दृष्टिपुरा गतो यो मार्ताण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः गावो मृगाः सम्मुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे आशाः समस्ता मुदिता भवन्ति गाढं तमोद्योर्विजहाति विश्वक ग्राम्या जनः कर्मणि सम्प्रवृत्ताः मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधाकाररवं द्विजेन्द्रः कुर्वन्ति कुत्रापि च वेदपाठं पान्थां मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे छात्रः सतीर्थेरथवा वयस्वे सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्याध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे शीतार्तदेहा मनुजः प्रसन्नः
कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे येन हि कामुस्मिककार्यजातं देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदाता मार्ताण्डमाकाशमणिं तमीडे ब्रह्मेश हर्यादिसमस्तदवाः श्रुता हि नो चाक्षुषगोचरास्ते साक्षादसौ दृष्टिपुरागतो यो मार्ताण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः गावो मृगाः सम्मुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे आशः समस्ता मुदिता भवन्ति गाढं तमोद्योर्विजहाति विश्वक ग्राम्या जनः कर्मणि सम्प्रवृत्ताः मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधाकाररवं द्विजेन्द्रः कुर्वन्ति कुत्रापि च वेदपाठं पान्थां मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे छात्रः सतीर्थेरथवा वयस्वे सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्याध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे शीतार्तदेहा मनुजः प्रसन्नः कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे येन हि कामुस्मिककार्यजातं देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदाता मार्ताण्डमाकाशमणिं तमीडे ब्रह्मेश हर्यादिसमस्तदवाः श्रुता हि नो चाक्षुषगोचरास्ते साक्षादसौ दृष्टिपुरागतो यो मार्ताण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः गावो मृगाः सम्मुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे आशः समस्ता मुदिता भवन्ति गाढं तमोद्योर्विजहाति विश्वक ग्राम्या जनः कर्मणि सम्प्रवृत्ताः मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधाकाररवं द्विजेन्द्रः कुर्वन्ति कुत्रापि च वेदपाठं पान्थां मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे देवालये क्वापि नराश्च नार्यः
पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे। छात्रः सतीर्थैरथवा वयस्वे सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्याध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे। शीतार्तदेहा मनुजः प्रसन्नः कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे। येन हि कामुस्मिककार्यजातं देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदाता मार्ताण्डमाकाशमणिं तमीडे। ब्रह्मेश हर्यादिसमस्तदवाः श्रुता हि नो चाक्षुषगोचरास्ति साक्षादसौ दृष्टिपुरागतो यो मार्ताण्डमाकाशमणिं तमीडे। सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः। यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः गावो मृगाः सम्मुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे। आशाः समस्ता मुदिता भवन्ति गाढं तमोद्योर्विजहाति विश्वक ग्राम्या जनः कर्मणि सम्प्रवृत्ताः मार्तण्डमाकाशमणिं तमीडे। स्वाहा स्वधाकाररवं द्विजेन्द्रः कुर्वन्ति कुत्रापि च वेदपाठं पान्थां मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे। देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे। छात्रः सतीर्थैरथवा वयस्वे सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्याध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे। शीतार्तदेहा मनुजः प्रसन्नः कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे। येन हि कामुस्मिककार्यजातं देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदाता मार्ताण्डमाकाशमणिं तमीडे। ब्रह्मेश हर्यादिसमस्तदवाः श्रुता हि नो चाक्षुषगोचरास्ति साक्षादसौ दृष्टिपुरागतो यो मार्ताण्डमाकाशमणिं तमीडे। सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः। यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः गावो मृगाः सम्मुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे। आशाः समस्ता मुदिता भवन्ति
गाढं तमोद्योर्विजहाति विश्वक ग्राम्या जनः कर्मणि सम्प्रवृत्ताः मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधाकाररवं द्विजेन्द्रः कुर्वन्ति कुत्रापि च वेदपाठं पान्थां मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे छात्रः सतीर्थेरथवा वयस्वे सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्याध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे शीतार्तदेहा मनुजः प्रसन्नः कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे येन हि कामुस्मिककार्यजातं देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदाता मार्ताण्डमाकाशमणिं तमीडे ब्रह्मेश हर्यादिसमस्तदवाः श्रुता हि नो चाक्षुषगोचरास्ति साक्षादसौ दृष्टिपुरागतो यो मार्ताण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः गावो मृगाः सम्मुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे आशः समस्ता मुदिता भवन्ति गाढं तमोद्योर्विजहाति विश्वक ग्राम्या जनः कर्मणि सम्प्रवृत्ताः मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधाकाररवं द्विजेन्द्रः कुर्वन्ति कुत्रापि च वेदपाठं पान्थां मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे छात्रः सतीर्थेरथवा वयस्वे सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्याध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे शीतार्तदेहा मनुजः प्रसन्नः कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे येन हि कामुस्मिककार्यजातं देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदाता मार्ताण्डमाकाशमणिं तमीडे ब्रह्मेश हर्यादिसमस्तदवाः श्रुता हि नो चाक्षुषगोचरास्ति साक्षादसौ दृष्टिपुरागतो यो मार्ताण्डमाकाशमणिं तमीडे
सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः। यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः। गावो मृगाः सम्मुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे। आशाः समस्ता मुदिता भवन्ति गाढं तमोद्योर्विजहाति विश्वक। ग्राम्या जनः कर्मणि सम्प्रवृत्ताः मार्तण्डमाकाशमणिं तमीडे। स्वाहा स्वधाकाररवं द्विजेन्द्रः कुर्वन्ति कुत्रापि च वेदपाठं। पान्थां मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे। देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति। गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे। छात्रः सतीर्थेरथवा वयस्वे सार्धं हसन्तो निकटं गुरूणां। गच्छन्ति विद्याध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे। शीतार्तदेहा मनुजः प्रसन्नः कुर्वन्ति कार्याणि समीहितानि। विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे। येन हि कामुस्मिककार्यजातं देवादिसन्तोषकरं विभाति। योऽसौ विवस्वान् सकलार्थदाता मार्ताण्डमाकाशमणिं तमीडे। ब्रह्मेश हर्यादिसमस्तदवाः श्रुता हि नो चाक्षुषगोचरास्ते। साक्षादसौ दृष्टिपुरागतो यो मार्ताण्डमाकाशमणिं तमीडे। सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः। यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः। गावो मृगाः सम्मुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे। आशाः समस्ता मुदिता भवन्ति गाढं तमोद्योर्विजहाति विश्वक। ग्राम्या जनः कर्मणि सम्प्रवृत्ताः मार्तण्डमाकाशमणिं तमीडे। स्वाहा स्वधाकाररवं द्विजेन्द्रः कुर्वन्ति कुत्रापि च वेदपाठं। पान्थां मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे। देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति। गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे। छात्रः सतीर्थेरथवा वयस्वे सार्धं हसन्तो निकटं गुरूणां। गच्छन्ति विद्याध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे। शीतार्तदेहा मनुजः प्रसन्नः कुर्वन्ति कार्याणि समीहितानि। विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे।
येन हि कामुस्मिककार्यजातं देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदाता मार्ताण्डमाकाशमणिं तमीडे ब्रह्मेश हर्यादिसमस्तदवाः श्रुता हि नो चाक्षुषगोचरास्ते साक्षादसौ दृष्टिपुरागतो यो मार्ताण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः गावो मृगाः सम्मुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे आशः समस्ता मुदिता भवन्ति गाढं तमोद्योर्विजहाति विश्वक ग्राम्या जनः कर्मणि सम्प्रवृत्ताः मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधाकाररवं द्विजेन्द्रः कुर्वन्ति कुत्रापि च वेदपाठं पान्थां मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे छात्रः सतीर्थेरथवा वयस्वे सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्याध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे शीतार्तदेहा मनोजः प्रसन्नः कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे येन हि कामुस्मिककार्यजातं देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदाता मार्ताण्डमाकाशमणिं तमीडे ब्रह्मेश हर्यादिसमस्तदवाः श्रुता हि नो चाक्षुषगोचरास्ते साक्षादसौ दृष्टिपुरागतो यो मार्ताण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः गावो मृगाः सम्मुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे आशः समस्ता मुदिता भवन्ति गाढं तमोद्योर्विजहाति विश्वक ग्राम्या जनः कर्मणि सम्प्रवृत्ताः मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधाकाररवं द्विजेन्द्रः कुर्वन्ति कुत्रापि च वेदपाठं पान्थां मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या
मार्तण्डमाकाशमणिं तमीडे। छात्रः सतीर्थेरथवा वयस्वे सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्याध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे। शीतार्तदेहा मनुजः प्रसन्नः कुर्वन्ति कार्याणि समीहितानि। विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे। येन हि कामुस्मिककार्यजातं देवादिसन्तोषकरं विभाति। योऽसौ विवस्वान् सकलार्थदाता मार्ताण्डमाकाशमणिं तमीडे। ब्रह्मेश हर्यादिसमस्तदवाः श्रुता हि नो चाक्षुषगोचरास्ति। साक्षादसौ दृष्टिपुरागतो यो मार्ताण्डमाकाशमणिं तमीडे। सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः। यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः। गावो मृगाः सम्मुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे। आशाः समस्ता मुदिता भवन्ति गाढं तमोद्योर्विजहाति विश्वक। ग्राम्या जनः कर्मणि सम्प्रवृत्ताः मार्तण्डमाकाशमणिं तमीडे। स्वाहा स्वधाकाररवं द्विजेन्द्रः कुर्वन्ति कुत्रापि च वेदपाठं। पान्थां मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे। देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति। गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे। छात्रः सतीर्थेरथवा वयस्वे सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्याध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे। शीतार्तदेहा मनुजः प्रसन्नः कुर्वन्ति कार्याणि समीहितानि। विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे। येन हि कामुस्मिककार्यजातं देवादिसन्तोषकरं विभाति। योऽसौ विवस्वान् सकलार्थदाता मार्ताण्डमाकाशमणिं तमीडे। ब्रह्मेश हर्यादिसमस्तदवाः श्रुता हि नो चाक्षुषगोचरास्ति। साक्षादसौ दृष्टिपुरागतो यो मार्ताण्डमाकाशमणिं तमीडे। सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः। यस्योदयेनाब्जवनं प्रसन्नं प्रीतो भवत्याशुरथाङ्गवर्गः। गावो मृगाः सम्मुदिताश्चरन्ति मार्तण्डमाकाशमणिं तमीडे। आशाः समस्ता मुदिता भवन्ति गाढं तमोद्योर्विजहाति विश्वक। ग्राम्या जनः कर्मणि सम्प्रवृत्ताः
मार्तण्डमाकाशमणिं तमीडे स्वाहा स्वधाकाररवं द्विजेन्द्रः कुर्वन्ति कुत्रापि च वेदपाठं पान्थां मुदा सर्वदिशो व्रजन्ति मार्तण्डमाकाशमणिं तमीडे देवालये क्वापि नराश्च नार्यः पुष्पादिभिर्देववरं यजन्ति गायन्ति नृत्यन्ति नमन्ति भक्त्या मार्तण्डमाकाशमणिं तमीडे छात्रः सतीर्थेरथवा वयस्वे सार्धं हसन्तो निकटं गुरूणां गच्छन्ति विद्याध्ययनाय शीघ्रं मार्तण्डमाकाशमणिं तमीडे शीतार्तदेहा मनुजः प्रसन्नः कुर्वन्ति कार्याणि समीहितानि विद्यां यथा प्राप्य विदः प्रभग्ना मार्ताण्डमाकाशमणिं तमीडे येन हि कामुस्मिककार्यजातं देवादिसन्तोषकरं विभाति योऽसौ विवस्वान् सकलार्थदाता मार्ताण्डमाकाशमणिं तमीडे ब्रह्मेश हर्यादिसमस्तदवाः श्रुता हि नो चाक्षुषगोचरास्ति साक्षादसौ दृष्टिपुरागतो यो मार्ताण्डमाकाशमणिं तमीडे सूर्याष्टकमिदं पुण्यं ध्यात्वा सूर्यं पठेद्यदि रोगाः सर्वे विनश्यन्ति नूनं सूर्यप्रसादतः।